जय जय श्री सीताराम, जय बालाजी महाराज। प्रिय भक्तों, यदि आपको शत्रु बहुत ज़्यादा परेशान कर रहे हैं, आपके सभी कार्य बनते बनते बिगड़ जाते हैं, कारणवश रुक जाता है व बिगड़ जाता है, आपके घर में हमेशा कलेश बना रहता है, आपके घर में भूत प्रेत जैसी बाधा नकारात्मक शक्ति हमेशा बनी रहती है, आपके धंधा व व्यवसाय में नुकसान हो रहा है, आपकी कोई भी इच्छा, बड़ी से बड़ी इच्छा बहुत दिनों से पूरी नहीं हो रही है, तो आज से हम आपको सभी को संकट मोचन श्री हनुमान जी महाराज का मंत्र बताने जा रहा हूं। आप जब भी समय मिले, दिन या रात में, कोई भी कार्य करते समय या बिस्तर पर लेटे लेटे या बैठे बैठे ही प्रभु श्री हनुमान जी महाराज का विशेष ध्यान करके सिर्फ 2 मिनट निकालकर इस महाशक्तिशाली मंत्र को सुने। इस महामंत्र के प्रभाव से स्वयं बजरंगबली जी आपके जीवन में सभी विघ्न बाधा व संकट में भूत प्रेत बाधा जैसी नकारात्मक शक्तियां हमेशा के लिए समाप्त कर देंगे। आपके सभी सफलता के लिए द्वार खोल देंगे और जीवन में बड़ी से बड़ी इच्छा व मनोकामना शीघ्र ही पूरी कर देंगे। प्रिय भक्तों, यदि आप मन से कोई भी बड़ी से बड़ी इच्छा है वह बहुत दिनों से पूरी नहीं हो रही है, आपका शत्रु आपको बहुत ज़्यादा परेशान कर रहा है, बिना वजह बार बार परेशान कर रहा है, आपके व्यवसाय व धंधा में बहुत ज़्यादा नुकसान हो रहा है, आपके ऊपर कर्ज का भार बढ़ता जा रहा है, घबराइए मत। इस महाशक्तिशाली मंत्र को किसी एक समय, दिन में एक बार या रात में प्रभु श्री हनुमान जी महाराज का विशेष ध्यान करके पूरा सुने। यकीन मानिए स्वयं बजरंगबली जी तत्काल कृपा होगी, जीवन की सभी परेशानी तुरंत खत्म होकर आपकी बड़ी से बड़ी इच्छा व मनोकामना पूरी होगी। आपका कठिन से कठिन कार्य व बहुत ही दिनों से रुका कार्य आसानी से सेवा सरल से पूर्ण होगा। आपके जीवन में सुख ही सुख, समृद्धि व संपन्नता बढ़ने लगेगी। प्रिय भक्तों, यदि आप प्रभु श्री हनुमान जी महाराज का पूरा भरोसा करके इस महाशक्तिशाली मंत्र का जाप करेंगे या श्रवण करेंगे तो यकीन मानिए आपकी हर इच्छा अवश्य पूरी होगी। प्रभु श्री हनुमान जी महाराज की कृपा जरूर प्राप्त होगी। प्रिय भक्तों, आइए बिना देर किए इस महाशक्तिशाली मंत्र को सुने। इससे पहले आप सभी भक्तों से छोटा सा निवेदन है कि अपने सनातन धर्म से जुड़े रहने के लिए चैनल को सब्सक्राइब करके कमेंट में जय श्री राम, जय बालाजी महाराज लिखकर अपनी हाजिरी जरूर लगा दें। प्रिय भक्तों, मंत्र कुछ इस प्रकार है, बहुत ही ध्यान से इस मंत्र को सुने। वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय। वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय। वज्रकराय वज्र रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय वज्र रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय वज्र रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय वज्र रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय वज्र रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय वज्र रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय वज्र रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय वज्र रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय वज्र रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय वज्र रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय वज्र रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय। वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय वज्ररामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय वज्ररामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय वज्ररामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय वज्ररामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय रामदूताय स्वाहा। ओम नमो हनुमते रुद्रावताराय वज्रदेहाय वज्रनखाय वज्रमुखाय वज्ररामाय वज्रदंताय वज्रकराय वज्ररामदूताय स्वाहा।